ओम नमस्ते गणपत ॐ भद्रं कर्णैभिः शृणुयाम देवः भद्रं पश्चिमाक्षभिर्यजत्रः स्थिरैरङ्गैस्तुष्टु वा सनोभि विषमदेवैतं यदायुः ॐ स्वसि न इन्द्रो रुद्धश्रवाः स्वसि न पूषा विश्ववेदाः स्वसि न सार्षोऽष्ठनेमि स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्ति शान्ति शान्तिः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षात् आत्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अव त्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानुमवशिष्यम् अवपश्चात्तात् अव पुरस्तात् अवोत्तरातात् अव दक्षिणात्तात अवचोर्धात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वम् आनन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दात्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्त्वो जायते सर्वं जगदिदं तत्त्वस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वम् अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः स्थिति नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायान्ति नित्यं त्वं ब्रह्मास् त्वं विष्णु त्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास् त्वं ब्रह्मभूर्भुवस्वरो गणादि पूर्वमुच्चार्य वर्णादि तदनन्तरम् अनुस्वारः परतरः अर्धे दुलसितं तारेण रुद्धम् एतत्तवमनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यं रूपम् अनुस्वारश्च अन्त्यरूपं बिन्दुरुत्तररूपं नादः सन्धानं संहिता सन्धि सैषा गणेशविद्या कनकऋषिः निचृद्गायत्री छन्दः गणपतीर्देवता ॐ गन् गणपतेय नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्विभ्राणं मूषकध्वजं रक्तलम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पै सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणं मचुतम् आविर्भूतै च यादो प्रकृति पुरुषात्परम् एवं ध्यायात् यो नित्यं स योगियोगिनान्वरः नमो व्रातपतये नमो गणपतये नमः प्रथमपतये नमस्ते स्थूलम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं दर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानुमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरातात् अव दक्षिणात्तात् अवचोर्थात्तात् अवाद्धरातात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वम् आनन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्त्वो जायते सर्वं जगदिदं तत्त्वस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि नि त्वं गुणत्रयातीतः त्वम् अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितियोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायान्ति नित्यं त्वं ब्रह्मास् त्वं विष्णु त्वं त्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं त्वं सूर्यस् त्वं चन्द्रमास् त्वं ब्रह्मभूर्भुवस्वरो कनादि पूर्वमुच्चार्य वर्णादि तदनन्तरम् अनुस्वारः परतरः अर्धे दुलसितं तारेण रुद्धम् एतत्तवमनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यं रूपम् अनुस्वारश्च अन्त्यरूपं बिन्दुरुत्तररूपं नादः सन्धानं संहिता सन्धि सैषा गणेशविद्या कनकऋषिः निचृद्गायत्री छन्दः गणपतीर्देवता ॐ गन् गणपतेय नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् एकदन्तं चतुरहस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्विभ्राणं मूषकध्वजं रक्तलम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पे पूजितं भक्तानुकम्पिनं देवं जगत् कारणं वचुतम् आविर्भूतै च श्रुष्टयादौ प्रकृते पुरुषात्परम् एवं ध्यायाति यो नित्यं स योगियोगिनान्वरः नमो व्रातपतये नमो गणपतये नमः प्रथमपतये नमस्ते स्थूलम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं दर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानुमवशिष्यम् अवपश्चात्तात् अव पुरस्तात् अवोत्तरातात् अव दक्षिणात्तात अवचोर्धात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वम् आनन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्त्वो जायते सर्वं जगदिदं तत्त्वस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वम् अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितियोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायान्ति नित्यं त्वं ब्रह्मास् त्वं विष्णु त्वं त्वं वायुस्त्वं त्वं चन्द्रमास् त्वं ब्रह्मभूर्भुवस्वरो गणादि पूर्वमुच्चार्य वर्णादि तदनन्तरम् अनुस्वारः परतरः अर्धे दुलसितं तारेण रुद्धम् एतत्तवमनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यं रूपम् अनुस्वारश्च अन्त्यरूपं बिन्दुरुत्तररूपं नादः सन्धानं संहिता सन्धि गणेशविद्या कनकऋषिः निचृद्गायत्री छन्दः गणपतीर्देवता ॐ गन् गणपतेय नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् एकदन्तं चतुरहस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्विभ्राणं मूषकध्वजं रक्तलम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पै सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणं मचुतम् आविर्भूतै च शुष्कम् यादो प्रकृते पुरुषात्परम् एवं ध्यायात् यो नित्यं स नमो व्रातपतये नमो गणपतये नमः प्रथमपतये नमस्ते स्थूलम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः ॐ भद्रं कर्णेभि शृणुयाम देवः भद्रं पश्चिमाक्षभिर्यजत्रः स्थिरैरङ्गैस्तुष्टु वा सनोभिः विषमदेवैतं यदायुः ॐ स्वसि न इन्द्रो रुद्धशवाः स्वसि न पूषा विश्ववेदाः स्वसि न तिष्ठनेमि स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्ति शान्ति शान्तिः